सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः। कथं सन्ति सर्वे उत्तमाः खलु? अनिल महोदय। महोदय, भवान् कथम् अस्ति? अहमपि कुशली अस्मि। गृहपाठं दत्तवान् अस्मि गतसप्ताहे। दृष्टवन्तः वा भवन्तः सर्वे? आं महोदय, अहं कृतवान् महोदय। तत्र कुत्रापि काठिन्यम् अस्ति वा? क्लेशः कुत्रापि नास्ति? उत्तमम्। तर्हि अधुना शत्रुप्रत्ययस्य पठनं वर्तमानम् अस्ति, अधुना प्रचलन् अस्ति। तर्हि शत्रुप्रत्यये किं दृष्टवन्तः? तत्र कः विशेषः अस्ति शत्रुप्रत्यये? तत्र क्रियाद्वयम् एकस्मिन् समये यदा क्रियाद्वयं प्रचलति चेत् तदा शत्रुप्रत्ययः क्रियाद्वयं प्रचलति, परञ्च केवलं क्रियाद्वयमेव वा महोदय? उदाहरणं कार्यकर्तारः जलं पिबन् वार्तालापं कुर्वन् अन्यान् पश्यन् उपविशति इति अपि भवितुमर्हति। यदा ते किं वदामः आङ्ग्लभाषायां मल्टिटास्किङ्ग् कर्तुं शक्नुवन्ति चेत् संस्कृते अपि भवितुमर्हति। कार्यकर्तारः जलं पिबन्तः वार्तालापं कुर्वन्तः अन्यान् पश्यन्ति इति भवितुमर्हति। अस्तु। अनन्तरम् एतदपि अस्माभिः दृष्टं खलु, गच्छन् गच्छन्तौ गच्छन्तः। तर्हि पुनः एकवारम् अत्र अहं लिखामि। प्रदीप महोदय, एक प्रश्नः अस्ति। बालकः पाठं पठन्, so पाठं is द्वितीया विभक्ति, right? So the पाठं, so shatra should also be द्वितीया, no? Okay. So basically कस्मिन् प्रयोगे अस्ति अयं वाक्यम्, इदं वाक्यं कस्मिन् प्रयोगे अस्ति? बालकः पाठं पठन् अस्ति वा पठन्ति वा पठति, क्षम्यतां, पठन् अस्ति। कस्मिन् प्रयोगे अस्ति? कर्तरि अस्ति वा? कर्तरि। कर्तरि। पाठम् इति शब्दः कर्मपदमस्ति खलु? कर्मपदमस्ति, अतः पाठं द्वितीया एकवचने वा बहुवचने भवति। अत्र बालकः पाठं पठन्, अत्र पठन् इति शब्दः अस्ति, कस्य विशेषणमस्ति? बालकस्य कर्तुः विशेषणमस्ति खलु? Okay. So my homework, I've done everything wrong. एवं वा? ओहो। Okay. नमस्कारः महोदय। नमस्कारः। क्षम्यतां, गतसप्ताहे नागरपञ्चमी आसीत्। एवं वा? अस्तु अस्तु। अस्मिन् मासे बहवः उत्सवाः भवन्ति, अतः जानामि। व्रताः, पूजनं। अस्तु, अग्रे पश्यामः। अत्र पठन् इति रूपम् अस्ति, प्रथमा एकवचने। अत्र द्वितीयान्तं रूपं किमस्ति? पठन्तौ। बहुवचने पठन्तः। अग्रे पठन्तौ। पठन्तः। पठन्तं
पठन्तौ पठतः। पठन् प्रथमा विभक्तौ एकवचने। बालकः पठन् अस्ति वा बालकः पठन् दूरदर्शनं पश्यति। बालकौ पठन्तौ दूरदर्शनं पश्यतः। बालकाः पाठं पठन्तः दूरदर्शनं पश्यन्ति। योग्यं वा? आं महोदय। अनन्तरं पठन्तं। पठन्तं कथं वा योजनीयं? पठन्तम्। अहं पठन्तं बालकं पश्यामि। उत्तमम्। अधुना एतद् वाक्यम् अत्र लिखामि। बालकः पाठं पठन् बालकः पाठं पठन् पिबति इति स्वीकरोतु। अधुना पिबति। कीदृशः बालकः अस्ति? पाठं पठन् बालकः पिबति इति वस्तुतः रूपं भवति। अधुना द्वितीयान्तं रूपं कथमस्ति? पठन्तं। पाठं पठन्तं बालकं अहं पश्यामि इति भवति वा? योग्यमस्ति वा? पाठं पठन्तं बालकं कृपया जलं ददातु। पाठं पठन्तं बालकम् अत्र आह्वयतु। यत्र कुत्रापि बालकम् इति द्वितीया विभक्तौ अस्ति तत्र सर्वत्र वयं पाठं पठन्तं बालकम् इति योजयितुं शक्नुमः। सत्यं वा अनिल कुमार महोदय? आं महोदय। एकं वाक्यं करोतु, नूतनं वाक्यं। छात्रः जानन् न वदामि। गृहकार्य एकं वाक्यम् अस्ति। त्वं जानन् अपि न वदसि इति वाक्यमासीत् खलु? त्वं जानन् अपि न वदसि। अत्र बालकमिति स्वीकृत्य वदतु। त्वं जानन् महोदय अत्र बालकमिति करोतु। बालकं बालकमिति पदं द्वितीया विभक्तौ भवेत्। बालकं जानन्तं बालकं। किमर्थं जानन्तं? माता बालकं ताडयति। माता बालकम् आह्वयति। माता बालकम् आह्वयति। योग्यं वा? माता बालकम् आह्वयति। कीदृशं बालकम् आह्वयति? माता पाठं पठन्तं बालकं वा संस्कृतं जानन्तं बालकं। अधुना बालकः पाठं पठति इति वाक्यं स्वीकरोतु। माता पाठं पठन्तं बालकम् आह्वयति। पाठं पठन्तं बालकम् आह्वयति। करोति महोदय? माता आह्वयति खलु? माता अस्ति खलु कर्ता। माता आह्वयति। माता बालकम् आह्वयति इति वाक्यं सरलं वाक्यम् अस्ति। आम् आम् महोदय। अधुना बालकस्य विशेषणं किम् अस्ति? पाठं पठन्तं बालकं खलु? आम् आम् महोदय। अवगच्छति वा? अस्तु। अत्र क्रिया एकम् अस्ति, द्वे न अस्ति। भवतु नाम तत्र क्रिया एका एव अस्ति। माता आह्वयति। आह्वयति एकम् अस्ति। पाठं पठन्तं पठन् आल्सो एकम् अस्ति। अत्र वस्तुतः किम् अस्ति महोदय? माता बालकम् आह्वयति इति वाक्यं योग्यमस्ति वा महोदय? आम् महोदय। अधुना बालकम् इति कर्मपदमस्ति। आम् महोदय।
बालकस्य विशेषणम् अधुना किमस्ति? पठन्तम्। पठन्तम् इति बालकस्य विशेषणमस्ति इति वा न वा? आम् महोदय। बालकः पाठं पठति इति वाक्यद्वयं स्वीकरोतु अधुना अत्र। बालकः पाठं पठन् अस्ति अस्ति इति लिखतु। हाँ, अधुना अत्र पठन् इति बालकस्य क्रियापद विशेषणम् अस्ति वा न वा? आम् आम् महोदय। अधुना बालकम् आह्वयति इति योग्यमस्ति। आम् अधुना बालकः बालकं द्वितीया विभक्तौ अस्ति एकवचने। आम् अत्र पठन् इति यदा पठत् इति स्वीकुर्मः प्रातिपदिकं पठन्तं, तर्हि माता कीदृशं बालकम् आह्वयति? पठन्तं बालकं। पठन्तं बालकम् आह्वयति। पुनः कीदृशं पठन्तं बालकम् आह्वयति? पाठं पठन्तं बालकम् आह्वयति। पाठं पठन्तं बालकं। तर्हि वाक्यम् अन्ततो गत्वा किं भवति? माता पाठं पठन्तं बालकम् आह्वयति। योग्य अस्ति वा इति? आम् महोदय। सो पाठं पठन्तं च द्वितीया विभक्ति अस्ति। पाठं तथैव भवति खलु, कर्तरि प्रयोगे अस्ति खलु, पाठं पठन्तं। both are in द्वितीया विभक्ति अस्ति। both are we'll see that later on. तृतीया अपि कर्तुं शक्यते तत्र। माता पाठं पठन्तं अधुना अत्र किञ्चित् भिन्नं वाक्यं स्वीकरोतु। बालकाः पाठं पठन्तः सन्ति। माता अधुना किं भवति अत्र? स्वप्ना महोदय भवती प्रयत्नं करोतु। माता रूपाणि अत्र सन्ति। अत्र एतेषु स्वीकरोतु एकं रूपं। माता पाठं पठतः बालकान् आह्वयति। उत्तमम्, उत्तमम्। माता पाठं पठतः बालकान् आह्वयति। कार्तिक महोदय स्पष्टमस्ति वा? आम् महोदय। बालकाः क्रीडन्तः सन्ति। बालकाः, अधुना किञ्चित् भिन्नं स्वीकुर्मः। बालकाः क्रीडन्तः सन्ति। बालकाः किं कुर्वन्ति? बालकाः क्रीडन्ति इत्युक्ते बालकाः क्रीडन्तः सन्ति। तान् बालकान् माता आह्वयति। माता क्रीडतः बालकान् आह्वयति। क्रीडतः बालकान् आह्वयति। स्पष्टम्। माता शिशुः क्षीरं पिबतुं शिशुं लालयति। माता क्षीरं पिबन्तं शिशुं लालयति। मुख्यवाक्यं किमस्ति? माता शिशुं लालयति। माता क्षीरं पिबन्तं शिशुं लालयति। उत्तमम्। अनु महोदय एकं वाक्यं करोतु। अहम् अत्र वक्ष्यामि अत्र वाक्यानि। बालकः पाठशालां गच्छति। बालकः पाठशालां गच्छति। माता बालकं किं वदामः? आह्वयति। तथैव स्वीकरोतु। अनु महोदय। माता पाठशालां गच्छन्तं बालकं आह्वयति वा? उत्तमम्, आह्वयति। माता पाठशालां गच्छन्तं बालकम् आह्वयति। गीता पूजारी, गीता महोदय। बालकाः पाठशालां गच्छन्ति। माता बालकान् आह्वयति। करोतु।
पाठशालां गच्छतः बालकान् माता आह्वयति। माता आह्वयति। उत्तमम्। तृतीयान्तं करोतु। पठत्, अत्र किं भवति? पठता पठता। अनन्तरं पठता पठाभ्यां पठद्भ्यां पठद्भ्यां पठद्भिः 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 पठद्भिः। माता पठता बालकेन सह गच्छति। माता पठता बालकेन, पाठं पठता बालकेन सह गच्छति। माता पाठं पठता पठता बालकेन सह पाठशालां गच्छति। पठद्भिः करोतु एकं वाक्यं। सुकन्या महोदय भवती स्वीकरोतु। महिला रुदद्भिः पुत्रैः सह गृहम् आगच्छति। रुदत् किं वदति? रुदद्भिः पुत्रैः सह माता गृहम् आगच्छति। रुदन्तं रुदन्तौ रुदतः रुदता रुदद्भ्यां रुदद्भिः रुदद्भिः पुत्रैः सह गृहम् आगच्छति माता। उत्तमं। वा महिला। अग्रे अनिल महोदय भवान् स्वीकरोतु। पठता पठता वा किं कमपि एकं धातुं स्वीकृत्य वदतु। तृतीया विभक्तौ। खाद धातु। तो खादता खादद्भ्यां खादद्भिः। खादता बालकेन खादता बालकेन पिबति। खादता बालकेन जलं पिब्यते। उत्तमम्। कर्मणि प्रयोगः भवितुमर्हति, योग्यमस्ति। बालकेन पाठशाला गम्यते। बालकः आनन्देन पाठं पठति। अधुना करोतु। बालकेन पाठशाला गम्यते। बालकेन पाठशाला गम्यते। बालकः आनन्देन पाठं पठति। ओके। अयं बालकः पाठशाला गच्छति, पाठशालां गच्छति। पठति। आनन्देन पाठं पठता बालकेन पाठशाला गम्यते। उत्तमम्। आनन्देन पाठं पठता बालकेन पाठशाला गम्यते। महोदय अत्र पाठमेव भविष्यति वा पाठेन भविष्यति वा? पाठमेव भवति। पाठमेव भविष्यति। तत्र किमपि परिवर्तनं न भवति। न भवति। यदि वयं माता आनन्देन बालकेन पाठिता श्लाघते। किञ्चित् श्लाघते। तत्र खण्डनम् आसीत्, पुनः एकवारं वदतु कृपया। माता श्लाघते। माता बालकं श्लाघते। अस्तु वा? माता पाठं पठिता बालकेन श्लाघते। बालकं श्लाघते। माता कं श्लाघते? माता बालकं श्लाघते।
क्षम्यतां, बालकं श्लाघते। तर्हि तथैव भवति खलु, माता पाठं पठन्तं बालकं श्लाघते। पठन्तं बालकं श्लाघते। स्वप्ना महोदय स्पष्टमस्ति वा? आं महोदय। करोतु एकं तृतीयान्तं वाक्यम् अत्र। अध्यापकः पाठं पाठयति। अध्यापकः पाठं पाठयति। अधुना पुस्तकेन अध्यापकः पुस्तकेन पाठं पाठयति। अधुना अत्र अध्यापकः कर्ता अस्ति। कर्ता अधुना एकं नूतनं वाक्यं करोतु यत्र अध्यापकः इति तृतीया विभक्तौ अस्ति। अध्यापक पुस्तकेन पाठयता। पुस्तकेन पाठयता। अध्यापकेन द्वितीयं वाक्यं करोतु, सरलं वाक्यं करोतु। अध्यापकेन किं क्रियते? पुस्तकेन पाठं पाठयति। अध्यापकेन, अस्तु, अध्यापकः पाठं पाठयति, अनन्तरं with what he teaches, right? अध्यापकेन पुस्तकेन पाठं पाठयति, no? इति भवितुमर्हति। अध्यापकः What other thing he is doing? अध्यापकः पुस्तकेन पाठं पाठयति। अग्रे अध्यापकः अध्यापकेन, अध्यापकः किं वदति? बालकं बालकं पश्यति। पश्यति। अधुना किं भवति? पुस्तकेन पाठयता अध्यापकः पुस्तकेन पाठयता बालकं पश्यति। कथं भवति? पुस्तकेन पाठयता अध्यापकः बालकं पश्यति। पाठयता, परञ्च अत्र अध्यापकः अपि तृतीयान्तं भवेत् खलु। किमर्थम् अध्यापकेन? why should that become? पुस्तकेन पाठयता is तृतीया विभक्ति, no? Okay, let us do what yours. वदतु, किं वदति अधुना? पुस्तकेन पाठयता। पुस्तकेन पाठं पाठयता। अध्यापकेन पाठयता। अध्यापकेन किं क्रियते? बालकं अध्यापकेन बालकः दृश्यते। योग्यमस्ति वा? अध्यापकेन बालकः दृश्यते इति वाक्यमस्ति। अध्यापकेन बालकः दृश्यते। अधुना पुनः अध्यापकः कीदृशः
कीदृशेन अध्यापकेन पुस्तकेन पाठं पाठयता अध्यापकेन बालकः दृश्यते। यदा बालकस्य अपि अत्र विशेषणं योजनीयमस्ति चेत् अध्यापकेन चतुरः बालकः दृश्यते। पुस्तकेन पाठं पाठयता अध्यापकेन चतुरः बालकः दृश्यते। योग्यमस्ति वा? आम् आम् महोदय एकवाक्यं अध्यापकः आनन्देन पठता बालकं श्लाघते। इति योग्यं वा? अध्यापकः आनन्देन किं पठता बालकं श्लाघते। पठन्तं बालकं श्लाघते। तत्र मम प्रश्नः तदेव आसीत्। पठन्तं बालकं भवति वा पठता? पठनक्रिया कः करोति? बालकं करोति। बालकः करोति। बालकस्य विशेषणम् अस्ति खलु? अधुना बालकः कर्मपदमस्ति, तर्हि पठता इति तस्य विशेषणमपि कस्यां विभक्तौ भवेत्? पठन्तं, आनन्देन पठन्तं बालकं अस्तु। यदि वयम् आनन्देन बालकेन सह गच्छति चेत् भविष्यति चेत् पठता बालकेन आनन्देन पठता बालकेन सह गच्छति इति भवति। पठता चतुर्थी विभक्तौ किं भवति रूपं? पठते पठद्भ्यां पठद्भ्यां पठद्भ्यः पठते। बालकः पाठं पठति। पिता पुत्राय जलं ददाति। बालकः पाठं पठति। पिता पठते पुत्राय जलं ददाति। उत्तमं। पिता पठते पुत्राय जलं ददाति। योग्यमस्ति वा? पठते पुत्राय, पठते यत्किमपि छात्राय पठते। अनन्तरं पठद्भ्यां पठद्भ्यः। यदि स्त्रीलिङ्गे भविष्यति चेत् तत्र परिवर्तनं भविष्यति किल? स्त्रीलिङ्गे रूपं भिन्नमस्ति। यदि पुत्री उपयोगं कर्तुम् इच्छन्ति चेत् तत्र पठतेपि स्त्रीलिङ्गरूपं पठति। पठते इति पुल्लिङ्गरूपमस्ति, स्त्रीलिङ्गरूपं भिन्नमस्ति, तदग्रे पश्यामः। तत्र पठत्यै भविष्यति। पठत्यै इति भविष्यति। अस्तु। पठद्भ्यः शिक्षकः छात्रेभ्यः प्रश्नपत्रं ददाति। शिक्षकः छात्रेभ्यः प्रश्नपत्रं ददाति। कीदृशेभ्यः छात्रेभ्यः प्रश्नपत्रं ददाति? पठद्भ्यः छात्रेभ्यः प्रश्नपत्रिकां ददाति। छात्राः कोलाहलं कुर्वन्तः सन्ति। छात्राः कोलाहलं कुर्वन्तः सन्ति। शिक्षकः छात्रेभ्यः प्रश्नपत्रं ददाति। कोलाहलं कुर्वन्तः कुर्वद्भ्यः छात्रेभ्यः प्रश्नपत्रिकां ददाति शिक्षकः अध्यापकः। अनु आनंद महोदय स्पष्टमस्ति वा? आम् महोदय।
स्पष्टमस्ति, धन्यवादः। स्वप्ना महोदय स्पष्टमस्ति खलु? आम् आम्। पठद्भ्यः। पञ्चम्यां रूपं कथमस्ति? पठतः ततः पठद्भ्यां पठद्भ्यां पठद्भ्यः पुनः पठद्भ्यः। बालकः पाठं पठति, बालकात् लेखनीं स्वीकरोतु। भवान् बालकात् लेखनीं स्वीकरोतु। कथं भवति? पठतः बालकात् लेखनीं स्वीकरोतु। पठतः बालकात् लेखनीं स्वीकरोतु। पाठं पठतः बालकात् लेखनीं स्वीकरोतु। बालकाः किं वदामः, छात्राः छात्रात् किं स्वीकुर्मः? छात्राः प्रश्नपत्रिकाः लिखन्तः सन्ति। शिक्षकः छात्रेभ्यः प्रश्नपत्रिकाः स्वीकरोति। क्लिष्टमस्ति वा? छात्राः प्रश्नपत्रिकाः लिखन्तः सन्ति। अधुना ते लिखन्तः सन्ति। शिक्षकः किञ्चित् कठोरः अस्ति। किं करोति? शिक्षकः छात्रेभ्यः प्रश्नपत्रिकाः स्वीकरोति। क्षम्यताम्, अत्र स्वीकरोति। अधुना किं भवति? करोतु स्वप्ना महोदय, सुकन्या महोदय, क्षम्यताम्, भवती करोतु। प्रश्नपत्रिकाः लिखद्भ्यः छात्रेभ्यः शिक्षकः प्रश्नपत्रिकाः स्वीकरोति। लिखद्भ्यः प्रश्नपत्रिकाः लिखद्भ्यः छात्रेभ्यः शिक्षकः प्रश्नपत्रिकाः स्वीकरोति इति भवति। पञ्चम्याम् अनन्तरं षष्ठ्यां पठतः अनन्तरं पठताम् पठतः पाठं पठतः बालकस्य नाम गोविन्दः। पाठं पठतः बालकस्य गृहं मुम्बै नगरे अस्ति। योग्यमस्ति वा स्वप्ना महोदय? आम् महोदय। करोतु एकं वाक्यं। Okay, let's repeat. Balakam, no, what was your sentence, sir? अत्र षष्ठी। पठतः बालकस्य पाठं पठतः बालकस्य पाठं पठतः बालकस्य नाम रमेशः। इतोपि एकं नूतनं वाक्यं करोतु स्वप्ना महोदय। प्रथमं सरलं वाक्यं करोतु। शिक्षकस्य नाम गजाननः। शिक्षकस्य नाम गजाननः।
पाठम पाठम पाठयतः पाठम पाठयतः शिक्षकस्य नाम गोविंद गजानन योग्यं वा? अनिल महोदय। रुदतः शिशोः माता कुत्र अस्ति? रुदतः शिशोः माता कुत्र अस्ति? उत्तमम्। इतोपि करोतु। धावितानां बालकानां रमेशः ज्येष्ठः। उत्तमं, बहु उत्तमं। धावितानां बालकानां रमेशः ज्येष्ठः। तत्र सप्तमी अपि योजयितुं शक्नुमः। षष्ठी सप्तमी विकल्पेन। पठतां छात्राणां नामानि अत्र निर्दिष्टानि। उत्तमं, बहु उत्तमं, सम्यक्। नामानि अत्र निर्दिष्टानि। उत्तमम्। अनु आनंद महोदय भवती करोतु एकं वाक्यं। क्षम्यतां मम पुत्रः अत्र चिन्ता नास्ति, किञ्चित् कोलाहलं करोति। अस्तु अस्तु, कोलाहलं वयं स्वीकुर्मः। करोतु एकं वाक्यं। रुदितः न पुत्रः अभवत् किल? कोलाहलं कुर्वतः शिशोः नाम किम्? कोलाहलं कुरुतः शिशोः नाम आदित्यः। कोलाहलं कुर्वतः शिशोः नाम आदित्यः। उत्तमं। कुर्वतः वा कुरुतः? कुर्वन्। आम्। कुर्वन्तः, कुर्वन्तं, कुर्वन्तौ, कुर्वतः, अनन्तरं कुर्वतः। कोलाहलं कुर्वतः शिशोः नाम आदित्यः। अनिल महोदय। आदित्यः। प्रथम सरल वाक्य एव। प्रथमं करोतु, सरलं वाक्यं। रामस्य अनुजः लक्ष्मण। रामस्य अनुजः लक्ष्मणः। उत्तमम्। अधुना रामस्य अनुजः लक्ष्मणः। रामः वनं गच्छति। रामः वनं गच्छति। वनं गच्छन् रामः। वनं गच्छतः। आमां वनं गच्छत रामस्य अनुजः लक्ष्मणः। वनं गच्छतः रामस्य अनुजः लक्ष्मणः। अधुना रामस्य अनुजः लक्ष्मणः। रामः भोजनं करोति। रामः भोजनं करोति। भोजनं कुर्वतः भोजनं कुर्वतः रामस्य अनुजः लक्ष्मणः। भोजनं कुर्वतः रामस्य अनुजः लक्ष्मणः। उत्तमम्। अधुना भिन्ना क्रिया करोति रामः। रामः किं करोति? रामः रावणं मारयति। रामः रावणं मारयति। करोतु, स्वीकरोतु। रावणं मारयतः रामस्य अनुजः लक्ष्मणः। मारयति, मारयन्, मारयतः, मारयन्तौ, मारयन्तः, मारयन्तं, मारयन्तौ, मारयतः। आम्। मारयतः रावणं मारयतः रामस्य। रावणं मारयतः मारयतः रामस्य रावणं मारयतः रामस्य अनुजः लक्ष्मणः। शस्त्रभृतः रामस्य अनुजः लक्ष्मणः। शस्त्रभृतः शस्त्रभृतः
Shastra, one who is holding the weapon. Ah. Shastramratam, Shastramratam. पठतः अनन्तरं सप्तमी किं भवति? पठते, पठति, पठति, पठतोः, पठतोः, पठत्सु, पठसु, पठत्सु, पठत्सु, सु, पठति, पठतोः, पठत्सु, पठति, पठति बालके श्रद्धा अस्ति। हाँ, पठति बालके शिक्षकस्य श्रद्धा अस्ति। उत्तमम्। पठतोः, पठतोः बालकयोः शिक्षकस्य श्रद्धा अस्ति। पठत्सु बालकेषु, पठत्सु बालकेषु माता विश्वसति, माता विश्वसति। पठत्सु बालकेषु। स्वप्ना महोदय स्पष्टमस्ति वा? सप्तमी पठति, पठतोः, पठत्सु। तर्हि पुनः एकवारं पश्यामः। अत्र पठन्, पठन्तौ, पठन्तः, पठन्तं, पठन्तौ, पठतः, पठता, पठद्भ्यां, पठद्भिः, पठते, पठद्भ्यां, पठद्भ्यः, पठतः, पठद्भ्यां, पठद्भ्यः, पठतः, पठतोः, पठतां, पठति, पठतोः, पठत्सु, पठत्सु। शत्रु प्रत्ययः सप्तसु विभक्तिषु, सप्तसु विभक्तिषु। अग्रे गच्छामः वा? तर्हि एतत् सर्वं पुल्लिङ्गे अस्ति, पुल्लिङ्गे अस्ति। संबोधन अपि अस्ति वा महोदय? संबोधन अत्र अस्ति, क्षम्यतां, संबोधनं विस्मृतवान्। अत्र संबोधनं किं भवति? हे पठन्, हे पठन्, हे पठन्तौ, पठन्, हे पठन्तः। पठन्तः, हे पठ, हाँ, हे पठन् बालक, किं कथं भवति? हे पठन् बालकः, हे पठन् बालक अत्र आगच्छ, हे पठन् बालक अत्र आगच्छ, हे पठन्तः बालकाः अत्र आगच्छन्तु वा अत्र आगच्छत, आगच्छत, हाँ इति भवति। अग्रे अत्र यदा स्त्रीलिंगे अस्ति चेत् रूपाणि कथं सन्ति? भवन्तः सर्वे प्रायशः जानन्ति अधुना। पठन्ति, पठन्तौ, पठन्त्यौ न वा महोदय? पठन्तौ पठति किल गौरी शब्दवत् खलु? भवति शब्दवत्। पठन्यो, पठन्ति, पठन्त्यौ, पठन्त्यौ, पठन्त्यः। क्षम्यतां, पठन्त्यौ, पठ, नदी नद्यौ, नद्यः, पठन्त्यः, पठन्त्यः। महोदय किमर्थं पठन्ति इति वा? पठति नास्ति वा? पठन्ति भवति वा? हाँ, पठन्ति इति भवति, पठन्ति। किमर्थं नकार किमर्थं भविष्यति तत्र मध्ये? किमर्थं नकारः भविष्यति? तत्र किमर्थं भविष्यति इति अहं तु वस्तुतः न जानामि, परञ्च शत्रुप्रत्ययस्य प्रक्रिया अस्ति। तत्र प्रक्रियावशात् तत्र रूपं सिद्ध्यति। तत्र पठन्ति इति तत्र अस्ति, प्रायशः नुडागमः वा किमपि अस्ति, व्याकरण अंशः, सम्यक् न स्मरामि, परञ्च अत्र प्रक्रिया तत्र अस्ति। पठन्ति, दीर्घ इकारः भवति। दीर्घ इकार जानामि, तद् भवति, भवत्यो, भवत्यः, तत्र भवन्ति न अस्ति, भवति एव अस्ति किल? महोदय अहमपि चिन्तयामि तत् पठति बालिका अस्ति इत्येव समीचीनम्। एवं मया दोषः कृत्वा अहं पश्यामि एकनिमिषम्। पठन्ति एव महोदय। पुस्तके तु पठन्ति एव अस्ति। पठन्ति एव अस्ति महोदय। पठन्ति एव योग्यं खलु? पठन्ति, आं महोदय। क्रीडन्, क्रीडन्ति।
क्रीडन् क्रीडन्ति अस्ति खलु एकनिमिषं पुनः एकवारं तत्र केचन शब्दाः तु तत्र पठन् पठन्ति पठति इति अपि अस्ति तत्तु नपुंसकलिङ्गं वा सुकन्या न न विकल्पेन रूपः भवति इति विकल्पेन। चिन्तयामि There is किमपि a भवति rule. वा तत्र There's a रूपं rule. विकल्पेन रूपम् इति चिन्तयामि सम्यक् न जानामि परन्तु नपुंसकलिङ्गे अपि अस्ति When there is a नपुंसकलिङ्गे तु पठत् वा पठन्ति पठत् आम् पठन्ति एव महोदय हा पठन्ति एव क्षम्यतां पठन्ति एव अस्ति when there is a rasva akara, rasva a, then you add na. Patanti. So if the like dadati will not have, it will have dadati. it will have dadati. So anything other vishesha than rasva will not have na. In the half it na will not have be na. there. Yeah. It will not have. That's the rule. तर्हि अधुना सामान्य अस्तु ददत् ददति पुनः वदतु तत्र तत्र किमस्ति ददाति इति धातुः अस्ति खलु दा इति धातुः अस्ति ददति इति रूपम् अस्ति ददाति ददति तर्हि पुल्लिङ्गे रूपं कथमस्ति ददत् इति रूपम् अस्ति अत्र केचन विशेषाः धातवः सन्ति यत्र आकार अत्रापि बहुवचनरूपमेव महोदय ददाति ददति बहुवचनरूपम् अतः No, ददति the thing is pathati, right? So there's a pat, after that there's a rasva a. yeah So dadati is, there's a a. Bibheti will have a. So anything that has other than rasva a will not have na. योग्यं बरोबर yes अस्तु अस्तु For Srilinge. धन्यवादः अस्तु The rule is there in Bhasha Pravesha, page 173 and 174. द्वितीये भागे वा द्वितीयभागे वा प्रथमभागे आम् द्वितीयभागे. द्वितीये भागे अस्तु धन्यवादः महोदय अत्र किं भवति रूपं ददत् इति भवति श्रीवत्सः ददत् इति रूपं भवति खलु पुंलिङ्गे ददत्, स्त्रीलिङ्गे ददति. अस्तु ददत् अनन्तरं स्त्रीलिङ्गे किं रूपं भवति ददति. ददति इति भवति खलु आम् बिभ्यत् बिभ्यति. Same thing, karoti will be kurvan, kurvati. Kurvan, kurvati. कुर्वन् कुर्वति इति भवति खलु ददति अस्तु ददत् ददति ददत् उपयुज्य एकं वाक्यं कथं भवति ददत् क्षम्यताम् तस्य रूपाणि कथं सन्ति so can we do the rupani of dadat dadat किं भवति रूपाणि अत्र ददत् ददतौ ददत ददन्तः. Is that right? पुंलिङ्गे स्त्रीलिङ्गे पुल्लिङ्गे पुल्लिङ्गे एव ददत् तद् ददत् ददतौ ददतः ददत् ददतौ ददतः ददतं ददतौ ददतः एकनिमिषं पुनः एकवारं पश्यामः ददत् ददतौ ददतः ददतः ददतं ददतौ ददतं ददतौ ददतः ददतः ददता
ददता ददद्भ्याम ददद्भ्याम ददद्भिः ददद्भिः ददते पुनः ददद्भ्याम ददद्भ्यः ददद्भ्यः ददतः ददतः ददद्भ्याम ददद्भ्यः अनन्तरं ददतः ददतोः ददताम् ददतः ददतोः ददताम् ददताम ददति ददतोः ददतोः ददत्सु ददत् ददत्सु ददत्सु उत्तमम् ददत् ददत् ददतौ ददतः ददन् ददतं ददतौ ददतः हाँ मरुत् शब्दवत् चलति खलु मरुत् तकारान्त पुल्लिंग शब्दः तथैव कुर्वन् बिभ्यत् कुर्वन् भिन्नम् अस्ति कुर्वन् कुर्वन्तौ कुर्वन्तः इति भवति बिभ्यत् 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 बिभ्यत्तौ बिभ्यतः तथा भवति इतोपि किमपि विशेष अस्ति वा पुल्लिंगे वा स्त्रीलिंगे शृण्वन् अपि कुर्वन् इव महोदय शृण्वन् कुर्वन् इव भवति इतोपि प्राप्नुवन् गृहन् प्राप्नुवन् जानन् जानन् अग्रे कुर्वन् शृण्वन् जानन् गृह्णन् अपि भवति वा गृह्णन् गृह्णन् अपि गृह्णन् रुदन् पश्यन् विशेष नास्ति खलु विशेषण क्रीणाति क्रीणन् क्रीणन् इतोपि शक्नोति शक्नोति शक्नुवन्ति शक्नुवन् शक्नुवन् अनन्तरं विशेष तु गृह्णन् गृह्णन् तो जातं गृह्णन्ति गृह्णन् जिघ्राति जिघ्राति जिघ्रति जिघ्राति अस्ति जिघ्रति जिघ्रति जिघ्रतः जिघ्रन्ति इति भवति खलु जिघ्रनेव वा जिघ्रनेव अनन्तरं इतोपि एक धातु अस्ति दधाति दधाति महोदय दधाति तत्रापि दधत् इति भवति दधत भान् वा महोदय अर्थः दधाति इत्युक्ते धारयति दहति दहति इत्युक्ते टु बर्न् भान् अस्तु अस्तु दहति अस्तु तर्हि अग्रे गच्छामः अत्र स्त्रीलिंग रूपाणि कथं सन्ति अत्र स्त्रीलिंग पठन्ति पठन्तौ पठन्त्यः पठन्ति पठन्त्यौ पठन्त्यः नदी नद्यौ नद्यः पठन्ति पठन्ति पठन्तीं पठन्त्यौ पठन्तीः पठन्त्यौ पठन्तीः पठन्तीः स्वप्ना महोदय कथम् अस्ति तृतीयान्तं रूपम् अत्र पठन्त्या उत्तमं पठन्त्या पठन्तीभ्यां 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 पठन्तीभिः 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 अनिल महोदय चतुर्थ्यान्तं
अन्म्यूट् कृत्वा भवान् वदतु। म्यूट् मध्ये अस्ति महोदय। म्यूट् मध्ये अस्ति महोदय। आमां नदी शब्दवत् रैट् पठन् नद्याः नद्यै तो पठन्त्यै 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 पठन्तीभ्यां पठन्तिभ्यः अनु आनंद महोदय क्षम्यताम्। पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्तीभ्यां पठन्तीभ्यां पठन्तीभ्यः पठन्तीभ्यः। अग्रे गीता महोदय षष्ठ्यान्तं रूपं। पठन्त्याः पठन्त्योः पठन्त्याः पठन्त्योः पठन्त्योः पठन्तीनां पठन्तीनां। स्वप्ना महोदय सप्तमी विभक्तौ। पठन्त्यां पठन्त्योः पठन्त्योः नदीषु पठन्तीषु पठन्ति शु शु अस्ति वा सु मूर्धन्य सकार कथमस्ति? शु अस्ति वा सु अस्ति? सु पठन्तीषु नदीषु नदीषु पठन्त्यां पठन्तीषु। महिला पुस्तकं पठन्ती अस्ति। महिलाः पुस्तकं पठन्त्यः सन्ति। पश्यन्ति पश्यन्तौ पश्यन्तः। महिला दूरदर्शनं पश्यन्ती अस्ति। महिला दूरदर्शनं क्षम्यतां महिला दूरदर्शनं पश्यन्ती भोजनं पचति। महिला वार्तां शृण्वन्ति। महिला वार्तां शृण्वन्ति भोजनं पचति। It won't be Shrunvanti, right? Because Shrunoti will be, Nakara will not be there. So what will be the Rupam? Shrunvati. Shrunvati bhavati. Shrunvati. सुकन्या महोदय शृणोति किं रूपं भवति स्त्रीलिंगे? Shrunvanti. Not Vanti. No. Because Shrunoti, right? Okara is there. So the na will not be there. So it will be Shrunvati. Kurvati. Kurvati. Shrunvati. Shaknoti. Shaknoti. Anantaram. अस्तु. पठन्ति आदौ सरलानि रूपाणि स्वीकुर्मः. पठन्ति. तर्हि अधुना वाक्यद्वयं स्वीकुर्मः. अत्र शिक्षिका पाठं पाठयति. करोतु शत्रुप्रत्यय. शिक्षिका पाठं पाठयति. शिक्षिका पाठं पाठयन्ती अस्ति. शिक्षिका पाठं पाठयन्ती अस्ति. शिक्षिका पाठं पाठयति. शिक्षिका लिखति. क्रियाद्वयं युगपत् प्रचलति. करोतु शिक्षिका पाठं पाठयति. पाठं पाठयति शिक्षिका लिखति. शिक्षिका पाठं पाठयन्ती लिखति इति भवति. योग्यं वा? एक प्रश्नः अस्ति. अन्तर्जालमाध्यमेन यदा शिक्षिका पाठं पाठयति तो सा शिशुं लालयति. तादृशं वदनीयं चेत् कथं वदामः? तर्हि तत्र द्वितीयान्तं भवति खलु. माता शिशुं
न न तत्र प्रथमं माता शिशुं लालयति, अन्तर्जाल माध्यमेन पाठयन्ती शिक्षिका शिशुं लालयति। लालयति, धन्यवादः। शिशुं लालयति। संस्कृत कक्षायां भागं गृह्णाति। गृह्णाति किं भवति? गृह्णति भवति वा शत्रुवन्तन? गृह्णन्ति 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 नास्ति वा? यथा कुर्वती अस्ति खलु? गृह्णति कुर्वती गृहति गृह्णति गृह्णति गृह्णति। शिशुं लालयति, शिशुं लालयन्ति महिला, शिशुं लालयति महिला संस्कृत कक्षां भागं गृह्णाति। संस्कृत कक्षायां भागं गृह्णति छात्रा व भागं गृह्णति महिला शिशुं लालयति। आनंद महोदय? आम् आम् अवगतम्। योग्यं वा? तथा भवति। अस्तु तर्हि शृण्वन्ति, व्यवहरन्ति, परिशीलयन्ति। अधुना कथम् अग्रे? गायिका गायति, करोतु कार्तिक महोदय। गायिका गायति। गायिका गायन्ति गायिका गायन्ति अस्ति। गायिका गायन्ति अस्ति। गायिका गायति, गायिका गायति, गायिका श्रोतारं पश्यति। गायिका गायन्ति गायिका श्रोतारं पश्यति इति अपि योग्यं। गायिका गायन्ति श्रोतारं पश्यति इति अपि योग्यम्। वृद्धा पठति। गीता महोदय भवती स्वीकरोतु। वृद्धा पठति। पठन्ति वृद्धा अस्ति, वृद्धा पठन्ति अस्ति। वृद्धा पठन्ति अस्ति। वृद्धा कार्यं करोति। वृद्धा पठति, वृद्धा कार्यं करोति। पठन्ति वृद्धा कार्यं करोति। पठन्ति वृद्धा कार्यं करोति। सुकन्या महोदय, युवती खादति। खादन्ति युवती दूरदर्शनं पश्यति। युवती खादन्ति दूरदर्शनं पश्यति। युवती ही खादन्ति दूरदर्शनं पश्यति। उत्तमम्। उषा अत्र बालिका स्वीकरोतु। बालिका धावति। स्वप्ना महोदय। धावन्ति बालिका अस्ति। धावन्ति बालिका अस्ति। बालिका धावति, बालिका आनन्दम् अनुभवति। धावन्ति बालिका आनन्दम् अनुभवति। बालिका धावति, बालिका धावन्ति आनन्दम् अनुभवति। अत्र एकं वाक्यं दत्तमस्ति। अधिकारिणी चिन्तयति। कार्तिक महोदय, अधिकारिणी चिन्तयति। अधिकारिणी चिन्तयन्ति अस्ति। अधिकारिणी चिन्तयन्ति अस्ति। अधिकारिणी चिन्तयन्ति, अधिकारिणी लिखति। चिन्तयन्ति अधिकारिणी लिखति। अधिकारिणी। अधिकारिणी इति शब्दः। अधिकारिणी स्त्रीलिङ्गे अस्ति खलु? अधिकारिणी नदी शब्दः अधिकारिणी। अस्य पुल्लिङ्गरूपं किम् अस्ति?
अधिकारी अधिकारिः अधिकारी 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 ईकारात् अधिकारी अस्य प्रातिपदिकं किमस्ति? अधिकारिन् अधिकारी अधिकारी अत्र द्वितीयान्तं रूपं किमस्ति कार्तिक महोदय? अधिकारी द्वितीया विभक्ति वा? द्वितीयान्तं द्वितीयवचनं अस्तु क्षम्यताम् अधिकारिणः अधिकारिणः अग्रे अधिकारिणम् अधिकारिणौ अधिकारिणः नः तृतीया विभक्तौ अधिकार्या अधिकारिणा क्षम्यताम् अधिकारिणा अधिकारिभ्याम् अधिकारिभिः अधिकारिभ्याम् अधिकारिभ्याम् अधिकारिभिः चतुर्थी विभक्तौ चतुर्थी अधिकारये अधिकारिणे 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 अधिकारिभ्याम् अधिकारिभ्यः अधिकारिभ्यः पंचम्यम् अधिकारिणे अधिकार्यः अधिकारिणः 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 अधिकारिभ्याम् अधिकारिभ्यः षष्ठी अधिकारेः अधिकारिणः अधिकारिणः अधिकारिणोः अधिकारिणोः अधिकारिणाम् अधिकारिणाम् सप्तम्यन्तम् प्रथमा विभक्ति न सप्तमी विभक्ति सप्तमी अधिकारिणः इति षष्ठी अस्ति अधिकारिणी अधिकारिणी अधिकारिणोः अधिकारिषु अधिकारिषु योग्यम् हे अधिकारी द्विवचने कथं भवति? हाँ द्विवचने सप्तमी षष्ठी मध्ये अधिकारिणी अधिकारिणोः अधिकारिणोः सप्तमी बहुवचने अधिकारिषु संबोधनं हे अधिकारिन् अधिकारिन् न भवति अधिकारिण् न हरि शब्दवत् नास्ति नकारान्त अधिकार न अस्ति वा नास्ति महोदय नत्वं नास्ति वा? नत्वं नास्ति अधिकारिन् अधिकारिणौ अधिकारिणः हे अधिकारिन् हे अधिकारिण् न अस्ति खलु हे अधिकारिन् न महोदय स्वामिन् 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 तु योग्यमस्ति परञ्च अत्र नकारस्य न भवति खलु न भविष्यति इति मन्ये न महोदय अधिकार रेफः अस्ति किल तो निमित्तम् अस्ति तो नत्वं नास्ति वा? न पदस्य अन्ते खलु पदस्य अन्ते अधिकारिन् अधिकारिन् हे अधिकारिन् हे अधिकारिणौ हे अधिकारिणः योग्यं पदस्य अन्ते अस्ति तथैव द्वितीया विभक्तौ बहुवचने रामान् इति अस्ति खलु रामान् तत्र नकारस्य नकारः न भवति राम पदान्ते अस्ति अतः योग्यं नकारान्त शब्दाः पुल्लिङ्गशब्दाः वदतु अधिकारिन् इति नकारान्त शब्द अनिल महोदय इतोपि नकारान्त शब्दाः पुल्लिङ्गशब्दाः कुशलिन् कुशलिन् अहं कुशली अस्मि कुशलिन् उत्तमम् अग्रे गुणिन् उत्तमम् स्वामिन् राजन् इति अस्ति नकारान्त अनन्त नकारान्त राजन् रूपाणि भिन्नम् अस्ति इनन्त करोतु इ नकारात् पूर्वम् इ योगिन् उत्तमम्
अंत्रीण मन्त्रिण मंत्रीण मंत्रीण उत्तमम् प्राणिन् प्राणी प्राणिन् पक्षिन् प्राणिन् पक्षिन्, पक्षिन् इतोपि सन्यासिन् सन्यासिन् बहु उत्तमम् इतोपि कुशल विद्यार्थिन् विद्यार्थिन् बहु उत्तमम् विद्यार्थिन् योगिन् योगिन् जातम् अग्रे धनिन् धनिन् उत्तमम् धनिन् इतोपि युवकः शीघ्रकोपी अस्ति कोपिन् कोपिन् करिन् करिन् गजः करिणौ करिणः उदासीन् उदासीन् उत्तमम् गर्विन् अस्ति वा? गर्विन् अहं न जानामि पश्यामः गर्विन् इति पथिन् ज्ञानिन् पथिन् ज्ञानिन् उत्तमं ज्ञानिन पथिन् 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 इति अस्ति तस्य रूपाणि भिन्नानि सन्ति पथिन् तत्र पथिक् भविष्यति वा? पथिक् अपि अस्ति पथिन् इति अपि अस्ति पथा पथानौ पन्था पन्था पन्थानौ पन्थाः इति रूपाणि सन्ति अर्थं किम्? अर्थः कः? वन हू वॉक्स पथिन् मार्गे गच्छति पथिन् इति शशिन् महोदय शशिन् भिन्नं वा? शशिन् इति नपुंसकलिङ्गे अस्ति प्रायशः शशि शशिनौ शशिनः पुंलिङ्गे इति पुल्लिङ्गे अस्ति वा? आं महोदय अस्तु पुल्लिङ्गे अस्ति चेत् योग्यमस्ति शशिन् इति अनन्तरं ज्ञानिन् जातं विज्ञानिन् अनन्तरम् एतानि सर्वाणि नकारान्त पुल्लिङ्गशब्दाः मन्त्रीन् अनन्तरं गर्भिन् इति आगच्छति वा? गर्भिन् तत्र वस्तुतः स्त्रीलिङ्गे तत्र गर्भिणी इति आगच्छति परन्तु गर्भिन् तु अत्र सर्वत्र गर्भिण् अत्र सर्वत्र अधिकारिणी अत्र सर्वत्र यदा स्त्रीलिङ्गरूपम् इच्छामः चेत् कथं भवति यदा स्वामी अस्ति एकनिमिषम् स्वामी अत्र स्त्रीलिङ्गरूपं कथं अस्य प्रातिपदिकं किम् अस्ति स्वामी स्वामी इति पुल्लिङ्गे रूपे स्त्रीलिङ्गे रूपं किम् अस्ति स्वामिनी स्वामिनी योगी योगिनी योगी अत्र पुल्लिङ्ग स्त्रीलिङ्गे रूपं किम् अस्ति योगिनी ज्ञानी अत्र स्त्रीलिङ्गे रूपं किम् अस्ति ज्ञानी नी अग्रे अधिकारी अधिकारी अत्र स्त्रीलिङ्गे रूपं किम् अस्ति अधिकारी नी धनी अत्र रूपं किम् अस्ति धनिनी अनन्तरं योगी विज्ञानी इति रूपाणि बन्धिन् अपि भविष्यति वा? बन्धिन् बन्धी बन्धी आम् बन्धी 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 करिन् महोदय करिन् करिन् अपि अस्ति बन्धिनी करी करी इत्युक्ते गजः करीणी स्त्रीलिङ्ग हरिन् हरिण् हरिन् हरिणा भविष्यति हरिन् इति रूपं तु न दृष्टं मया इतोपि तर्हि स्त्रीलिङ्गे कथं भवति तस्य दीर्घ इकारः भविष्यति नकारान्त पुल्लिङ्गशब्दः राजन् इति अपि नकारान्त पुल्लिङ्गशब्दः अस्ति वा अनिल महोदय राजन्
अस्तु महोदय, परन्तु भिन्नमेव। भिन्न राजन् आत्मन् इति नकारान्त पुल्लिंग शब्दः अस्ति वा? आत्मन्। आं महोदय। आत्मन् राजन् आत्मन् राजन् आत्मन् इव भिन्न अस्ति। भिन्न अस्ति। राजन् राजन् सुकन्या महोदय स्वप्ना महोदय राजन् शब्दः राजन् इति पुल्लिंग शब्दः अस्ति नकारान्त तस्य रूपं वदतु। राजा राजा न जानाति। अस्तु सुकन्या महोदय भवती जानाति वा? राजा महोदय राजा राजानौ राजानः राजानं राजानौ राज्ञः राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञोः राजानां राज्ञां राज्ञां राज्ञी राज्ञी राजनी रूपद्वयमस्ति तत्र राज्ञी राजनी राज्ञी राजनी राज्ञोः राजसु राज अनन्तरं सम्बोधनं हे राजन् हे राजानौ हे राजानः हे राजानः। आत्मन् इति शब्दः अस्ति गीता महोदय भवती करोतु। आत्मन् नकारान्त पुल्लिंग शब्दः आत्मन् आत्मा आत्मनि आत्मानि आत्मा आत्मनि आत्मानि न न न न पुल्लिंग शब्द पुल्लिंग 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 आत्मा आत्मानौ आत्मानः आत्मानं आत्मानौ आत्मा आत्मान आत्मा आत्मानौ आत्मानः आत्मानः आत्मानं आत्मानौ आत्मा आत्मनः आत्मनः आत्मना आत्मभ्याम आत्मभिः आत्मने आत्मभ्याम आत्मभ्यः आत्मनः आत्मभ्याम आत्मभ्यः आत्मभ्यः आत्मनः आत्मनोः आत्मानां आत्मनि आत्मनोः आत्मनि आत्मनोः आत्मत्सु आत्मत्सु आत्मसु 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 हे आत्मन् हे आत्मानौ हे आत्मानः आत्मन् इति नकारान्त पुल्लिंग शब्दः। अनन्तरं ब्रह्मन् इति आत्मन् शब्दवत् एव प्रचलति ब्रह्मन् ब्रह्मन् इतोपि किमस्ति विशेष रूपाणि? यज्वन् महोदय यज्वन् यज्वन् आत्मानम् इव चलति आत्मन् आत्मनमेव यज्वन्। अनन्तरं राजा राजन् इति दृष्टवन्तः खलु परञ्च यदा महाराजः अस्ति चेत् आकारान्तः पुल्लिङ्गः आकारान्त पुल्लिंग शब्दवत् भवति महाराजः महाराजः भवति चेत् महाराजः महाराजौ महाराजाः इति भवति। अनन्तरं बुद्धिमत् इति शब्दः अस्ति बुद्धिमत् पुल्लिंगे रूपाणि कथं सन्ति कार्तिक महोदय? बुद्धिमान् बुद्धिमन्तौ बुद्धिवन्तः अग्रे बुद्धिमान् बुद्धिमं बुद्धिमन्तौ बुद्धिवन्तः बुद्धिमतः अधुना कृतं खलु गच्छन् गच्छन्तौ गच्छन्तः तथैव बुद्धिमन्तं बुद्धिमन्तौ बुद्धिमतः बुद्धिमता बुद्धिमता बुद्धिमद्भ्यां बुद्धिमद्भिः अत्र सरलम्। धीमत् धीमत् शब्दः अस्ति पुल्लिंग रूपं कथमस्ति धीमत्? प्रथम एकवचने बुद्धिमान् एव राइट बुद्धिमान् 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 धीमान् धीमन्तौ धीमन्तः धीमान् धीमन्तौ धीमन्तः अग्रे धीमन्तं धीमन्तौ धीमतः धीमता धीमद्भ्यां धीमद्भिः तथैव भवति। धनवान् धनवत् अस्ति चेत् धनवान् धन्वन्तौ धन्वन्तः धन्वन्तं धन्वन्तौ धन्वतः धन्वता धन्वद्भ्याम् इति भवति। इतोपि भवत् भवत् आल्सो लाइक दैट भवत् आल्सो लाइक दैट। अनन्तरं यावत् इज आल्सो लाइक दैट यावत् यावान् यावन्तौ यावन्तः यावन्तं यावन्तौ यावतः यावता यावद्भ्यां यावद्भिः एतावत् एतावता
सर्वे तव तु प्रत्ययः पुल्लिङ्गे एव। तथैव भवति। गतवत्, पृष्टवत्, पृष्टवान्, पृष्टवन्तौ, पृष्टवन्तः इति भवति खलु। यावत् इत्युक्ते तु यावत् तावत् तादृशमेव। तु यावान् यावत् तावत्। कथम् उपयोगं करणीयं? यावत् यावान्। तावत् इत्युक्ते तत्र अर्थद्वयमस्ति खलु। नपुंसकलिङ्गं खलु यावत् तावत्। यावत् तावत् नपुंसकलिङ्गं, परञ्च यावत् सौन्दर्यं भारते अस्ति तावत् सौन्दर्यम् अन्यत् कुत्रापि नास्ति इति एकं वाक्यं स्वीकरोतु। यावत् सौन्दर्यं, यावान् गभीरः विचारः अत्र क्रियते तावान् गभीरः विचारः कुत्रापि न क्रियते। विचारः यावान्, सौन्दर्यं यावत्। When we use it as avayam, it's yavat tavat. When we use it as visheshana, tishlungeshu bhavati. यावत् पर्यन्तं शिक्षकः न आगच्छति तावत् पर्यन्तं बालकः कोलाहलं कुर्वन्ति। So here it is a different meaning. यावत् तावत्, यावत् पर्यन्तं शिक्षकः न आगच्छति तावत् पर्यन्तं बालकाः क्रीडन्ति। So here यावत् तावत् is different. तत्र भिन्नम् अस्ति। अत्र अव्ययमस्ति वा? अव्ययमस्ति। यावत् पर्यन्तम् अहं गृहं न प्राप्स्यामि तावत् पर्यन्तं मम भार्या न खादति। यावत् तावत् भिन्नः अस्ति खलु। यावान् विचारः, यावान् आनन्दः अहम् अत्र प्राप्नोमि तावान् आनन्दः कुत्रापि न प्राप्नोमि। यावान् आनन्दः। अवगच्छति वा? अवगतम्, धन्यवादः। यावत् अर्थ य शब्दवत्, य शब्दवत् नास्ति। यावत्, य शब्द भिन्न अस्ति। यावत् सौन्दर्यं भारतदेशे अस्ति तावत् कुत्रापि नास्ति। यः सौन्दर्यं, यः न यत् सौन्दर्यं, यत् सौन्दर्यं भारतदेशे अस्ति अत्र गणयितुं न शक्नुमः। अत्र किं वदामः, तत्र क्वालिटेटिव् अस्ति खलु। यावत् सौन्दर्यं, यावत् औन्नत्यं, यावत् औदार्यं भारतीयेषु सन्ति, यावत् औदार्यं भारतीयेषु अस्ति तावत् औदार्यम् अन्यत्र कुत्रापि नास्ति। यत् क्वांटिटेटिव् अस्ति, क्वालिटेटिव् अस्ति, क्वांटिटेटिव् नास्ति। गणयितुं न शक्नुमः। यावत् क्वालिटेटिव् अस्ति, यत् शब्द, यत् तत्र अस्ति। यत् तत्र यत् क्वालिटेटिव् क्वांटिटेटिव् न। यः कार्यं करोति सः कर्मकरः। यत् मार्गे धावति तत् मम मित्रम्। So can I use yat instead of yavat? No, you cannot use. I cannot. यावता उदारता भारतीयाः प्रदर्शयन्ति यावती उदारता भारतीयाः प्रदर्शन्ति तावता उदारता कुत्रापि उदारता कुत्रापि न दृश्यते इति भवति। यावत् तावत् इत्युक्ते अग्रे यावत्, अनन्तरम् एतावत्, अनन्तरं कियत् कियान् आनन्दः, कियत् सौन्दर्यं, कियती श्रद्धा, कियत् धनं, कियती श्रद्धा, इतोपि कियत् शैत्यं तादृशमपि वक्तुं शक्नुमः वा महोदय? कियत् शैत्यं, कियत् is equivalent to when then. Yavat tavat when then bhavishyati kila. Till how much, that much. So As much तादृशं. Till the teacher doesn't come, till then the students are playing. That is how. This is one meaning. The other is qualitative. Yavat tavat. As much as, so much as तादृशं.
अस्तु यावत् माधुर्यं संस्कृत भाषायाम् अस्ति तावत् अन्यत्र अन्यासु भाषासु न दृश्यते तादृशं। नास्ति इति वक्तुं शक्नुमः। माधुर्यं माधुर्यम् इति अस्ति नपुंसकलिङ्गे अस्ति, अतः यावत्। सरलता अस्ति चेत् यावती सरलता, यावती सरलता। काठिन्यम् अस्ति चेत् यावत् काठिन्यम् इति भवति। तथैव कियत् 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 धनेन सह वाहनं क्रियते, सह वाहनं क्रीणाति। कियत् कियान् कियन्तौ कियन्तः कियन्तं कियन्तौ कियतः कियता कियता धनेन सह वाहनं क्रीणाति, कियता धनेन सह वाहनं क्रीणाति इति भवितुम् अर्हति। अवगच्छति वा अनिल महोदय? कियता धनेन 10 रूप्यकैः सह वाहनं क्रीणाति, 10 रूप्यकैः सह वाहनं क्रीणाति इति भवति खलु? So it is equivalent to as much. So what is the equivalent of as many? How many? Kiyat, kati. How many Kati. kati? Kati. How many So kati? yavat equivalent of as many? Yati or something like that? न तथा तो न। So how do we say as As many? many, that many, va? As many boys are there, that many girls are there. तस्य अनुवादम् अहं न जानामि, परन्तु कति कति इति वक्तुं, यत्र गणना भवति तत्र कति अस्ति, यत्र गणना न भवति तत्र क्वालिटेटिव् शब्दः अस्ति, विस्मरामि अधुना। परिमाणात्मकम् अस्ति, परिमाणात्मकम् अस्ति तत्र कियत् इति अस्ति, कियत् शब्दः। Kati, I mean like how many boys? Kiyan balakaha, kiyati kiyan balakaha, kiyati balikaha. Is that okay? Because even you न न even तथा न because भवति। Kiyan कति is not बालकाः countable, इति right? एव भवति। कति बालकाः, कति बालिकाः। But if you wanted to say that class has as many boys as the other class, how would you say that? समानमेव तादृशमेव वदनीयं वा? समानमेव। Then you can say that. समान संख्या एव सन्ति। समान संख्या। No, you can say that यावान् यावन्तो यावन्तः, यावन्तः बालकाः प्रथमा दीक्षायाम् अस्ति, तावन्तः बालकाः द्वितीया दीक्षायाम् अपि सन्ति इति भवितुम् अर्हति। इति योग्यं भवति। As long as you don't know the number, you can use yavan. Yeah. यावत्। Okay. You can say, you can even say like this: यावत् सौन्दर्यं भारतदेशे अस्ति, तावत् सौन्दर्यम् अमेरिकादेशे अपि अस्ति, ऑस्ट्रेलियादेशे अपि अस्ति इति अपि भवितुम् अर्हति। Saundaryam is okay because that is qualitative. But when it is quantitative, also we can use the same thing. We can use that. It looks like that. Yes. यावान् बालकाः, यावन्तः बालकाः संस्कृतकक्षायाम् अस्ति, ततोपि अधिकाः बालकाः आङ्ग्लकक्षायां सन्ति. We can say the reverse, whatever, but here it is applicable. It looks like that. यावन्तः बालकाः सन्ति, तावत्यः बालिकाः अपि सन्ति। Yes, we can do that. Astu. So, we got onto a different track. Okay, we were on this. Okay, अत्र पठन्ति पठन्त्यः। अत्र तर्हि बालिका पठन्ति अस्ति, बालिकाः पठन्त्यः सन्ति। अहं पाठं पठन्तीं बालिकां पश्यामि। अहं पाठं पठन्तीः बालिकाः पश्यामि। पाठं पठन्त्या बालिकया सह अहं गच्छामि।
पाठं पठन्तीभिः बालिकाभिः सह भाषते भाषते, शिक्षकः भाषते। पाठं पठन्त्यै बालिकायै जलं ददातु, फलरसं ददातु। पाठं पठन्तीभ्यः बालिकाभ्यः उपायनं ददातु। पठन्त्याः पठन्त्याः अनन्तरं पठन्त्याः पठन्त्याः बालि पठन्त्याः बालिकायाः पठन्त्याः पुष्पं बालिकायाः करोति। पुस्तकं स्वीकृतं पठन्त्याः बालिकायाः पुस्तकं स्वीकृतं पठन्त्याः बालिकायाः पुस्तकं स्वीकृतं मया अस्माभिः यत्किमपि। पठन्तीभ्यः बालिकाभ्यः पठन्तीभ्यः बालिकाभ्यः। ओ अत्र एकनिमिषम्। विद्युत् प्रवाह खण्डितः भवति। सर्वे द्रष्टुं शक्नुवन्ति वा?